ஸ்ரீமத் பாகவதம் 3வது ஸ்கந்தம் 9வது அத்தியாயம். அத நவமோऽध्यायः. ब्रह्मोवाच ज्ञातोऽसि मेद्य शुचिरान्ननुदेहभाजा न ज्ञायते भगवतो गतिरिध्यवध्यम्. नान्यद्वदस्ति भगवन्नपि तन्न शुद्धं माया गुणव्यतिकराद् यदुरुर्विभासि. रूपं यदेतदवबोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशदैकबीजं यन्नाभिपद्मभवनाथकमाविरासम्. नातः परं परम यद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्षः. पश्यामि विश्वसृजमेकमविश्वमात्मन् भूतेन्द्रियात्मकमतस्त उपाश्रितोऽस्मि. तद्वा इदं भुवनमङ्गलमङ्गलाय ध्यानेऽस्मनो दर्शितं त उपासकानां. तस्मै नमो भगवते अणुविधेम तुभ्यं यो अनादृतो नरकभाग्भिरसत्प्रसङ्गैः. ये तु त्वदीयचरणाम्बुजकोशगन्धं जिघ्रन्ति कर्णविवरैः श्रुतिवातनीतम्. भक्त्या गृहीतचरणपरया च तेषां नापैषिनाथ हृदयाम्बुरुहात् स्वपुंसाम्. तावद्भयं द्रविणगेहसुकृन्निमित्तं शोकस्पृहा परिभवो विपुलस्य लोभः. तावन्ममेत्य सदवग्रह आर्तिमूलं यावन्न तेऽङ्घ्रिम् अभयं प्रवृणीत लोकः. दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनात् विमुखेन्द्रियाये. कुर्वन्ति कामसुखलेशलवाय दीना लोभाभिभूतमनसो कुशलानि शाश्वतो. क्षुद्रित्रितादुभिरिमामुहुर्ध्यमानाः शीतोष्णवातवर्षैरितरेतरा च. कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मनवृक्रमसीदते मे. यावत् पृथक्त्वमिदमात्मन इन्द्रियार्थ मायाबलं भगवतो जनयेष्य पश्येत्. तावन्न संसृतिरसो प्रतिसङ्क्रमेत व्यर्थापि दुःखनिवहं वहति क्रियार्था. आज्ञापृतार्थकरणा निशिनिशयाना नानामनोरथधिया क्षणभग्ननिद्राः. दैवागतार्थरचना ऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति. त्वं भावयोगपरिभावितहृत्सरोज आसे श्रुतेक्षितपथो ननु नाथ पुंसाम्. यद्यद्धियात उरुगाय विभावयन्ति तत्तत्त्वपुप्रणयसे सदनुग्रहाय. नाते प्रसीदति तथोपचितोपचारैः आराधितः सुरगणैर्हृतिबद्धकामैः. यत्सर्वभूतदयया सदलभ्ययैको नानाजनेष्ववहितः सुहृदन्तरात्मा. पुंसामतो विविधकर्मप्रद्भराद्यैर्दानेन चोग्रतपसा व्रतचर्यया च. आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितकर्हि चेद्ध्रियतेन यत्र. शश्वत्स्वरूपमहसैव नीपितभेद मोहाय बोधदिशनाय नमः परस्मै.
विश्वोद्भवस्थितिलयेषु निमित्तलीला रासाय ते नम इदं चक्रुमेश्वराय यस्यावतार गुणकर्म विडम्बनानि नामानि येषु विगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यपावृतं वृतं तमजं प्रबध्ये यो वा अहं गिरिशश्च विभुस्वयं च स्थित्युद्भवप्रलयहेतव आत्ममूलम् भीत्वा त्रिबाद्भवहृद एक उरुप्रोहस्तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्म निरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्शने स्वे यस्तावदस्य बलवानिह जीविताशां सद्यशिनन्त्य निमिषाय नमोऽस्तु तस्मै यस्माद्बिभेम्यहमभिद्विपरार्तधिष्ण्यम् अमत्यासितसकललोकनमस्कृतं यतो तेऽपि तपो बहुसवो वरुरुत्समानस् तस्मै नमो भगवते धीमहाय तुभ्यम् तिर्यं मनुष्य विबुधातिषु जीवयोनिषु वात्मेच्छया आत्मकृतसेदुपरिप्सयायः रेमे निरस्तरतिरप्यवरुद्धदेहस् तस्मै नमो भगवते पुरुषोत्तमाय यो विद्ययानुपहुतोऽपि दशार्धवृत्त्या निद्रामुवाह जठरीकृतलोकयात्रः अन्तर्जले हि कशिपुस्पर्शानुकूला भीमोर्मिमालिनि जनस्य सुखं विवृण्वनो यन्नाभिपद्मभवनादहमासमेढ्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थ भवाय योग निद्रावसान विकसन्नलिने क्षणाय सोऽयं समस्तजगदां सुहृदेग आत्मा सत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मे दृशमनुस्पृशदात् यताहं स्रक्ष्यामि पूर्वदिदं प्रणतप्रियोऽसौ एष प्रपन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीतगुणावतारः तस्मिन् सविक्रममिदं सृजतोऽपि चेतो युज्ञितकर्मशमलं च यथा विजह्याम् नाभिहृदादिह सतोऽम्बसि यस्य पुंसो विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रमिदमस्य विवृण्वतो मे मारीरिशिष्टनिगमस्य गिरं विसर्गः सोऽसौ वदभ्रकर्णो भगवान् विवृद्ध प्रेमे स्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादं माध्व्या गिरापनयन्तात् पुरुषः पुराणः मैत्रेयोवाच स्वसम्भवं निशां ययैवं तपोविद्यासमाधिभिः यावन्मनोवचस्तुत्वा विरराम स खिन्नवत् अथा बिभ्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचैतसं तेन कल्पव्यतिकराम्बसा लोकसंस्थानविज्ञान आत्मनः परिकिद्यतः तमाहागाधया वाचा कश्मलं शमयन्निव श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावह
तन्मया आबादितं ह्यग्रे यन्मां प्रार्थयते भवान् भूयस्त्वं तप आतिष्ठ विद्यां चैव मदाश्रयां ताभ्यामन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्य पावृतान् तत आत्मनि लोके च भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन् मयि लोकांस्त्वमात्मनः यदा तु सर्वभूतेषु दारुष्वग्निमिव स्थितं प्रतिक्षक्षित मां लोको जह्यातर्ह्येव कश्मलम् यदा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वराज्यं मृच्छति नानाकर्मवितानेन प्रजा बह्वी शुश्रूषतः नात्मा वसिदत्यस्मिंस्ते वर्षीयान्मदनुग्रहः ऋषिमाद्यं न बध्नाति पापियां स्वां रजोगुणः यन्मनोमयि निर्बद्धं प्रजा संसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यमद्विचिकित्सायमात्मा मे दर्शितो बहिः नालेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कर्धाङ्गमत्स्तोत्रं मत्कथाभ्युदयाङ्गितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रं ते लोकानां विजयेच्छया यदस्तौषीर्गुणमयं निर्गुणं मानुवर्णयन् य एतेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैर्दानैर्योगसमाधिना राधं निःश्रये सम्पुंसां मत्प्रीतिस्तत्त्वविन्मदम् अहमात्मा आत्मानं दातः प्रेष्ठः सन् प्रेयसामपि अतो मयि कुर्याद् देहादिर्यत्कृते प्रियः सर्ववेदमयेनेदम् आत्मनात्मानात्मयोनिना प्रजा सृजयता पूर्वं याशमय्यनुशेरते